श्रीमद् वाल्मीकि रामायणं सुंदरकांडं एकषष्टितमः सर्गः। ततो जाम्बवतो वाक्यं अगृह्णन्त वनौकसः अंगद प्रमुखा वीरा हनुमांश महाकपिः प्रीतिमन्तस्ततः सर्वे वायुपुत्र पुरःसराः महेन्द्राग्रात् समुत्पत्य पुप्लुवुः प्लवगर्षभाः मेरुमन्दर सङ्काशा मत्ता इव महागजाः चादयन्त इवाकाशं महाकाया महाबलाः सभाज्यमानं भूतैस्ताम् भूतैस्तम् आत्मवन्तं महाबलं हनुमन्तं महावेगं वहन्तैव दृष्टिभिः राघवेच्छार्थनिर्वृत्तं कर्तुं च परमं यशः समाधाय समृद्धार्ता कर्मसिद्धिभिरुन्नताः प्रियाख्या नोन्मुखा सर्वे युद्धाभिनन्दिनः सर्वे राम प्रतीकारे निश्चितार्था समन्वितः मनस्विनः प्लवमाना स्वमाप्लुत्य ततस्ते काननौकसः नन्दनोपममासे दुर्वनम् द्रुमशतायुतं यत्तन्मधुवनं नाम सुग्रीवस्याभिरक्षितम् अदृश्यं सर्वभूतानां सर्वभूतमनोहरं यद्रक्षति महावीरः सदा दधिमुखः कपिः मातुलकपिमुख्यस्य सुग्रीवस्य महात्मनः ते तद्वनमुपागम्य बभूवुः परमोत्कटाः वानरा वानरेन्द्रस्य मनःकान्तं महावनम् ततस्ते वानरा दृष्ट्वा मधुवनं महत् कुमारमभ्यमायाचन्त बहु मधूनि मधुपिङ्गलाः ततः कुमारस्तान् वृद्धान् जाम्बवत् प्रमुखान् कपीन् अनुमान्य तद्ददौ तेषां निसर्गं लघुभक्षणे ते निःसृष्टा कुमारेण धीमता वालिसूनुना हरयस्समपद्यन्त द्रुमान् मधुकराकुल भक्षयन्त सुगन्धीनि मूलानि च फलानि च जग्मु प्रहर्षं ते सर्वे बभूवुश्च मदोत्कटाः ततश्चानुमता सर्वे सुसंहृष्टा वनौकसः मुदिताश्च ततस्ते च प्रनृत्यन्ति ततस्ततः गायन्ति केचित् प्रहसन्ति केचित् नृत्यन्ति केचित् प्रणमन्ति केचित् पठन्ति केचित् प्रचरन्ति केचित् प्लवन्ति केचित् प्रलपन्ति केचित् परस्परं केचित् उपाश्रयन्ति परस्परं केचित् अतिब्रुवन्ति द्रुमाद्रुमं केचित् अभिद्रवन्ति क्षितौ नगाग्रान् निपतन्ति केचित् महीतलात् केचित् उदीर्ण वेग महाद्रुमाग्रान् यति संपतन्ति गायन्तमन्यः प्रहसन्नुपैति रुदन्तमन्यः प्ररुदन्नुपैति रुदन्तमन्यप्रनुदन्नुपैति नुदन्तमन्यः प्रनदन्नुपैति समाकुलं तत्कपि सैन्यमासीत् मधुप्रपानोत्कटसत्त्ववेष्टं न चात्र कश्चिन्न बभूव मत्तो न चात्र कश्चिन्न बभूव दृप्तः ततो वनं तत्परिभक्ष्यमाणं द्रुमांश विद्वंसितपत्रपुष्पान् समीक्ष्य कोपाद्धदिवक्त्रमा नाम विनिवारयामास कपिः
कपींस्तान् सतै प्रवृद्धै परिभत्स्यमानो वनस्य गोप्ता हरिवृद्धवीरः चकार भूयो मतिमुग्र तेजा वनस्य रक्षां प्रति वानरेभ्यः उवाच काश्चित् परुषान् यभीतं सक्तं मन्याश्च तलै जगान समेत्य कैश्चित् कलहं चकार तथैव नाम्नोपजगाम काश्चित् कांश्चित् तैर्मदात् प्रतिवार्य वेगै बलाच तेन प्रतिवार्यमाणैः प्रदर्शने त्यक्त भयै समेत्य प्रकृष्यते चाप्यन वेक्ष्य दोषं न कैस्तु दन्दो तुदन्तो दशन्तस्तलैश्च पादैश्च समापयन्तः मदात् कपिं ते कपयः समन्तान् महावनं निर्विषयं च चक्रुः इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे एकषष्टितमः सर्गः।